त्रं शृणु मुनिश्रेष्ठ सर्वकाम शुभावहम् आज्ञाप्रदं च सर्वेषां गूढं वेदेषु नारदः प्रियव्रत उवाच नमो देव्यै महादेव्यै सिद्ध्यै शान्तयै नमो नमः शुभावै देवसेनावै षष्ठीदेव्यै नमो नमः वरदायै पुत्रदायै धनदायै नमो नमः सुखदायै मोक्षदायै षष्ठीदेव्यै नमो नमः शक्तिषष्ठां स्वरूपायै सिद्धायै च नमो नमः मायायै सिद्धयोगिन्यै षष्ठीदेव्यै नमो नमः सारायै शारदायै च परायै सर्वकारिण्यै बालाधिष्ठात्रिदेव्यै च षष्ठीदेव्यै नमो नमः कल्याणदायै कल्याण्यै फलदायै च कर्मणां प्रत्यक्षायै च भक्तानां षष्ठीदेव्यै नमो नमः पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठीदेव्यै नमो नमः शुद्ध सत्त्वस्वरूपायै वन्दितायै नृणां सदा हिंसाक्रोधवर्जितायै षष्ठीदेव्यै नमो नमः धनं देहि